रामाय शाश्वत सुविस्तृत षड्गुणाय सर्वेश्वराय बलवीर्यमहार्णवाय नत्वालिलङ्घयिषुरर्णवमुत्पपात निष्पीड्यतं गिरिवरं पवनस्य सूनुः चक्षोभवारिधिरनुप्रययौ च शीघ्रम् यादो गणैः सह तदीयबलाभिकृष्टः वृक्षाश्च पर्वतगताः पवनेन पूर्वम् क्षिप्तोर्णवेगिरिरुदागमदस्य हेतोः अथ शृणो दशानन कपीन्द्रचेष्टितं परं दिदेश किङ्करान् बहून् कपिर्निगृह्यतामिति समस्तशो विमृत्यवो वरादरस्य किङ्करा समासदन्महाबलं सुरान्तरात्मनो गजम् अशीतिकोटियूथपं पुरस्पराष्टकायुतं अनेकहेति संकुलं कपीन्द्रमावृणोद्बलं समावृतस्तथायुधैस्तताडितश्च तैर्भृशं चकारतान् समस्तशस्तलप्रहारचूर्णिता पुनश्च मन्त्रिपुत्रका सरावणप्रचोदिता गुणाभिरामम् सम्प्राप्य सर्वकपिवीरवरैः समेतः चूडामणिं पवनजः पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या रामोऽपि नान्यदनुदातुममुष्य योग्यम् अत्यन्तभक्तिभरितस्य विलक्ष्य किञ्चित् स्वात्मप्रदानमधिकं पवनात्मजस्य कुर्वन् समाश्लिषदमुं परमाभितुष्टः। श्रीमदानन्दतीर्थ भगवत्पादाचार्य विरचिते सुन्दरकाण्ड निर्णयो नाम 7मोऽध्यायः।